शुक्लंबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरादवाक्त्राद्य पारिसाद्य परसतं विघ्नं निघ्नन्ति सततं विश्वक्षेणं तमश्रये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरत्मजं वन्दे शुकतादं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वसिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरशान्तनवं पुनरेभाव्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्यकं परायणं स्तुवन्तः कमर्चन्तः प्राप्नुर्मानवः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोदितः तमेव चर्चयन् नित्यं भक्त्या पुरुषमव्ययम्। ध्यायान् सुवनमस्यं च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं सुवानित्यं सर्वदुःखातिको भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूताभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं सावेरर्चन् नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं या परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्यापिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगाक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापः भयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नम्नं सहस्रस्य वेदव्यासो महामुनिः छन्दनो सुप्तता देवो भगवान् देवकीसुतः अमृतां शुद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिसामाहृदयं तस्य शान्त्यर्थे विनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभाविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। अस्य श्रीविष्णुर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुस्तुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतां शुद्भावो भानुरीति बीजं देवकी नन्दनः षष्ठेति शक्तिः उद्भावः शोभनो देव इति परमो मन्त्रः शङ्खभृनन्दकी चक्रीति कीलकं शरण्गदन्वगदधर इति अस्त्रं रथङ्गपाणिरक्षोभ्य इति नेत्रं त्रिसामासमगः समेति कावचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः। ध्यानं क्षीरोदन्वत्प्रदेशी शुचिमणिविलाससैकते मौक्तिकानां मालाक्लुप्तसनस्तः स्फटिकमणिनिभैर्मुक्तिखैर्मण्डितङ्गः शुभ्रैरभ्रैरथभ्रैरुपरि विरचितैः मुक्तपीयूषः वर्षैः आनन्दिनः पुण्यादारिननिलगदतङ्कपाणिर्मुकुण्डाः भूपादौ यस्य नाभिर्व्याधसुरनिलश्चन्द्रौ सूर्यौ च नेत्रे कर्णावाशा शिरोधौर्मुखमपि दहनो यस्य अवस्थेयमाब्धिः
अन्तस्तं यस्य विश्वं सुरनरखगभोगिगन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। मेघाश्यामं पीठकौसय्यवासं श्रीवत्सङ्खं कौस्तुभोद्भसितङ्गं पुण्योपीठं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम्। नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे ससङ्गचक्रं सकिरीटकुण्डलं सपिटवस्त्रं सरसेरुहे क्षणम् सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य सिंहासनोपरि असीरमम्बुदश्यामम् आयताक्षमलङ्कृतं चन्द्रनानं चतुर्बाहुं श्रीवत्सङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमश्रये। ॐ विश्वं विष्णुर्वषट्कारो भूतभाव्या भवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानं परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोषेण एव च योगो योगाविदं नेता प्राधाना पुरुषेश्वरः नारसिंहः वापु श्रीमान् केशवः पुरुषोत्तमः सर्वः शिवस्थाणुर्भूतादिनिधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूषाम्बुरादित्य पुष्करक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्तवस्ता साविस्ता सविरो ध्रुवः अग्रयः शाश्वतः कृष्णो लोहिताक्ष प्रतार्दनः प्रभुतः श्रीककुब्धामा पवित्रं मङ्गलं परम् ईशानः प्राणदा प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धान्वी मेधावी विक्रमः क्रमः अनुत्तमो दुरादर्शः कृतघ्नः कृतिरत्मवान् सुरेशः शरणं शर्मा विश्वरेतः प्रजाभवः आह संवत्सरो व्यलय प्रत्यय सर्वदर्शनः अजः सर्वेश्वरा सिद्धः सिद्धि सर्वादिरच्युतः वृषा कपिरम्य आत्मा सर्वयोगः विनिश्रुतः वसुर्वसुमनः सत्यः समात्मः समितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा भभ्रुर्विश्वयोनिः शुचिश्रवाः अमृत शाश्वतस्थाणुर्वरारोहो महातपाः सर्वज्ञ सर्वविद्भानुर्विश्वक्षेणो जनार्दनः वेदो वेदाविदव्यांगो वेदांगो वेदवित्कविः लोकाध्यक्षः सूर्याध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्र चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनगो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रंशुरमोघः सुचिरुर्जितः अतीन्द्रसङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी विराहः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादितिः अनिर्देशः वपु श्रीमान् अम्य आत्मा महाधृदृक् महेशवासो महीभर्ता श्रीनिवासः सतं गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः मृत्यु सर्वदृक्सिंहः सन्दता सन्धिमन् स्थिरः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धामा सत्य सत्य पराक्रमः निमिषो निमिषास्राग्वी वाचस्पतिरुदारधीः अग्रणीः ग्रमणीः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षाः सहस्रपाट् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः आह संवर्तको वाणीरनिलोधरणीधरः सुप्रसदा प्रसन्नात्मा विश्वादृग्विश्वभुग्विभुः
सत्कर्ता सत्कृतः सदूर्जान्नुर्नारायणो नरः असंख्यो अप्रमेयात्मा विशिष्टः शिष्टकृशुचिः सिद्धार्थ सिद्ध संकल्पः सिद्धिदा सिद्धि साधनः वृषा हि वृषभो विष्णुर्विषा पर्वा विशोधरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभोजो दुर्धरो वाग्मी महेन्द्रो वासुदो वसुः नैकरूपार् बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः ऋद्धस्पष्टक्षरो मन्त्रश्चन्द्रं शूर्भास्करः द्युतिः अमृतां शुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मा पराक्रमः भूतभाव्यभवन्नाथः पवनः पवनो नलः कामः कामकृत्कण्ठः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तजित् इष्टो विशिष्टशिष्टेष्टः शिखण्डीनांशो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपं निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधारो धूर्यो वारदो वायुवाहनः वासुदेवो बृहद्भानुराडिदेवः पुरन्दरः अशोकस्तारणः तारः शूरः सूरिर्जनेश्वरः अनुकूलः शतवर्तः पद्मी पद्मानिभेक्षणः पद्मनाभोर्विन्दाक्षः पद्मगर्भः शरीरभृत् महारुद्रो वृद्धात्मा महक्षो गरुडाध्वजः अतुलः सरभो भीमः समायज्ञो हविर्हरिः सर्वलक्षण्यो लक्ष्मीवंशमितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दमुदरः सहः महिधारो महाभागो वेगावनामिताशनः उद्भावः शोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः समस्थानः सनदो ध्रुवः परार्धिः परमस्पष्टः सृष्टः पुष्टः शुभेक्षणः रामो विरामो विराटो मार्गो नयो नयो नयः वीरः शक्तिमातं श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुसुदर्शनः कालः परमेष्टि परिग्रहः युग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः सावरस्तानुः प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्विणः सविस्तोभुर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री शमः शमः समीहनः यज्ञलेज्योस्महेज्यश्च क्रतुः सत्रं सतं गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुकोशः सुखदः सुहृत् मनोहरो जिताक्रोधो वीराबाहुर्विदारणः स्वापना स्ववशो व्यापी नैकात्मनैककर्मकृत् वत्सलो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रं शूर्विधाता कृतलक्षणः गभस्ति नेमि सतवस्तः सीमो भूता महेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्या पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपोमृतपस्सोमा पुरुजित् पुरुषोत्तमः विनयो जयः सत्तसन्धो दशर्हा सत्वतं पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महोदादिशयोऽन्तकः अजो महार्ह स्वभाव्यो जितमित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतघ्नो मेदिनीपतिः त्रिपादा श्रीदशाध्याक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषिणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वङ्गोजितः कृष्णो धृतः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्करक्षो महामनाः भगवान् भगहानन्दी वनमाली हलेउदः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वखण्डपाराशूर्दारुणो द्रविणप्रदः दिवास्पृक्सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसमा समघः साम निर्वाणं भीषजं भिषक्
त्रिसंन्यासकृच्छमा शान्तो निष्ठः शान्तिपरायणम् शुभङ्ग शान्तिदा षष्ठः कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभक्षो वृषाप्रियः आनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमा कृच्छिवः श्रीवत्सवक्षः श्रीवासः श्रीपटिः श्रीमातम्बरः श्रीदा श्रीशा श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधारः श्रीकरः श्रेयः श्रीमं लोकत्रयश्रयः स्वाक्षाः स्वङ्गाः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कृतिश्चिन्न संशयः उदीर्णः सर्वतः चक्षुरनिशः शश्वतः स्थिरः भूषयो भूषणो भूतिर्विशोकाशोकनाशनः अर्चिस्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धः प्रतिरतः प्रद्युम्नोमितविक्रमः कालनेमि निहावीरः सौरी सूरजनेश्वरः तिलोकात्मा तिलोकेशः केशवः केशिहा हरिः कामदेवः कमापलः कमीकण्ठः कृतागमः अनिरदेश वापुर्विष्णुर्वीरो ननन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्मा विवर्धनः ब्रह्मविद् ब्रह्मणो ब्रह्मी ब्रह्मज्ञो ब्रह्मण प्रियः महाक्रमो महाकर्मा महातेज महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्य सवप्रिय स्तोत्रं स्तुतिः स्तोतरणप्रियः पूर्णाः पुरहिता पुण्य पुण्यकीर्तिर्नम्यः मनोजवस्तीर्थकारो वसुरेता वसुप्रदः वसुप्रदो वसुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः यः शूरसेनो यदुश्रेष्ठः सन्निवासः स्वमुनः भूतवासो वासुदेवः सर्वसयोऽंसुलनिलयो नलः दर्पः दर्पदो दृप्तो दुर्धरो धापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिर्शताननः एकनैकः सवाकाख्यं यत्तत्पदमुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वरङ्गश्चन्दनङ्गदी वीरः विषमाशून्यो घृताशिरचलश्चलः आमानिमानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्य सत्यमेधाधराधरः तेजो वृषो द्युतिधरः सर्वशस्त्रभृतं वरः प्रग्रहो निग्रहो व्याघ्रो नैकशृङ्गगदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपाट् समावर्तो निवृत्तात्मा दुर्जयोद्रत्रिक्रमः दुर्लभो दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गस्तुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भावः सुन्दरः सुन्दो रत्नानभः सुलोचनः आर्को वाजसना शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः महाहर्दो महागर्तो महाभूतो महानिधिः कुमुद कुन्दर कुण्डः पर्जन्यो पवनो निलः अमृताशोऽमृतवापु सर्वजन सर्वतोमुखः सुलभ सुव्रत शुद्ध सित्रुजित् शत्रुतापनः न्याघ्रोदोदुम्बरो स्वत्तश्चानुरन्ध्रनिषुद्धनः सहस्रार्ची सप्तजिवः सप्तैदः सप्तवाहनः अमूर्तिर्नगोचिन्त्यो भयाकृद्भयनाशनः अनुबृहत्कुशासूलो गुणावृन्निर्गुणो महान् अधृत स्वधृत स्वश्च प्रवंशो वंशवर्धनः भारभृत्कटितो योगी योगी स सर्वकामदः अश्रमाश्रमणः शमः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दन्तो दमयितादमः अपराजितः सर्वसाहो नियन्तनियमो यमः सत्त्वावान् सत्त्विकः सत्य सत्यधर्मपरायणः अभिप्रायः प्रियाहोरः प्रियकृत्प्रीतिवर्धनः विहायासा गतिर्ज्योतिर्सुरुचिर्हुतभुग् विभुः रविर्विरोचना सूर्यः सविता रविलोचनः अनन्तहुतभुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विण्णः सदामर्षि लोकधिष्ठानमद्भुतः सनत्सनतनातमः कपिलः कपिलव्ययः स्वस्तिद स्वस्तिकृत् स्वस्ति स्वस्तिभुक् दक्षिणः आरुद्रकुण्डली चक्री विक्रमरुजितशासनः सप्ततीकः सप्तसाहः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणशमिनं वरः विद्वतामो विताभयः पुण्यश्रवणकीर्तनः
व्युत्तरणो दुष्कृतिः पुण्यदुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः परवस्थितः अनन्तरूप अनन्तश्रीजितमन्युर्भयापहः चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भुर्भुवो लक्ष्मीः सुवीरो रुचिरङ्गदः जनानो जनजन्मादिर्भीमो भीमा पराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्ववागः शतपथचरः प्राणदः प्रणवः पनः प्रमाणं प्राणनीलाय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवस्वस्तरोस्तारः सविता प्रपतामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यग्नि यज्ञभृग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यमन्नमनादेव च आत्मा योनि स्वयं जातो वैखानः समज्ञानः देवकी नन्दना षष्ठा शितिशापापनाशनः शङ्खभृन्नन्दकी चक्री शरण्गदन्वगदधरः रथङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इति वनमाली गदीशारङ्गी शङ्खी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदीशारङ्गी शङ्खी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदीशारङ्गी शङ्खी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु इतीदं कीर्तनीयस्य केशवस्य महात्मनः नं नं सहस्रं दिव्यानामशेषेण प्रकीर्तितं या इदं शून्यान् नित्यमष्टपि परिकीर्तयेत् न शुभं प्राप्नुयात् किञ्चित् सौमुत्रेह च मानवः वेदन्तागो ब्रह्मणस्य क्षत्रियो विजयी भवेत् वैश्वधनसमृद्धस्य शूद्रसुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चर्थमप्नुयात् कामनापाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम् भक्तिमान्य सदोत्थाय शुचिस्तात् गतमानसः सहस्रं वासुदेवस्य नन्नमीतत् प्रकीर्तयेत् यश प्राप्नोति विपुलं नाति प्राधान्यमेव च यचलं श्रेयमाप्नोति श्रेय प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीरं तेजच्च विन्दति भावते रोगधूतिमान् बालरूपगुणान्वितः रोगर्तमुच्यते रोगद्बाधो मुच्यते बन्धनात् भयानिमुच्यते भीतस्तु मुच्यतापन्नापदः दीर्घान्यतितरत्याशु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवश्रयो मर्त्यो वासुदेवपरायणः सर्वपापा विशुद्धात्मा यति ब्रह्मा सनातनम् न वासुदेव भक्तानाम् अशुभं विदते क्वचित् जन्म मृत्यु जरा व्याधि नैवो भयं नैवोपजायते इमं सवमदीयनः श्रद्धा भक्ति समन्वितः युज्ये ततात्मसुखशान्तिः श्रीधृति स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्याऊ सचन्द्रार्कनक्षत्रखं दिशो भूर्महो दधिः वासुदेवस्य वीरेण विधृतानि महात्मनः सासुरसुरगन्धर्वं च यक्षरागराक्षसं जगद्वासे वार्तदेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजोबलं धृतिः वासुदेवात्मकन्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानमचरः प्रथमं परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः प्रशयो पितरो देवः महाभूतानि धातवः जन्गमा जन्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा संख्यं विद्याशिल्पादिकर्म च वेदशस्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथक् भूतन्यनेकशः दिलो लोकान् पाप्य भूतात्मा भुक्ते विश्वभुगव्याययः इमं सर्वं भगवतो विष्णुर्व्यासेन कीर्तितम् पतेद्यैच्छत् पुरुषाः श्रेया प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम् भजन्ति ये पुष्करक्षं नाते अन्ति परभवम् नाते अन्ति परभवम् ॐ नमः इति अर्जुन उवाच पद्मपत्र विशालक्ष पद्मनाभा सुरोत्तमा
भक्तानामनुरक्तानां त्राता भावा जनार्दन। श्रीभगवानुवाच यो मम नाम सहस्रेण स्तोतुमिच्छति पाण्डव श्लोहमेकेन श्लोकेन सुत एव न संशयः ॐ नमः इति। व्यास उवाच वासनाद् वासुदेवस्य वसितं भुवनत्रयम् सर्वभूतनिवासोऽसि वासुदेव नमस्तुते ॐ नमः इति। पार्वती उवाच केनोपायेन लघुना विष्णुर्नमः सहस्रकम् पठ्यते पंडिते नित्यं श्रोत्योम्यक्षमहं प्रभो। ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तातुल्यं राम नामावरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तातुल्यं राम नामावरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तातुल्यं राम नामावरानने। राम नामावरानन ओम नमः इति। ब्रह्मोवाच नमोऽस्तु अनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोडुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे ओम नमः इति। संजय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। श्रीभगवानुवाच अनन्यश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्यभियुक्तानां योगक्षेमं वहाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृताम् धर्म संस्थापनार्थाय संभवामि युगे युगे। अर्थाविषण्णाः शिथिलाश्च वितः गुणेषु च व्याधिवर्तमानाः संकीर्तनारायण शब्दमात्रं विमुक्तदुःखा सुखिनो भवन्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायति समर्पयामि। सर्वं श्रीकृष्णार्पणमस्तु। श्री रामकृष्णार्पणमस्तु।